ॐ गङ्गगणपतये नमः श्रीगणेशस्तुतिः नमस्ते वक्रतुण्डाय त्रिनेत्रं ददते नमः चतुर्भुजाय देवाय पाशाङ्कुशधराय च लम्बोदर नमस्तुभ्यं व्यं नाभिशेषाय ते नमः महदे चैकदन्ताय क्षूर्पकर्णाय ते नमः सिन्दुरारुणदे देहाय रक्तवर्णधराय च महाकायाय सूक्ष्माय गणेशाय नमो नमः सिद्धिबुद्धियुताय वृभूतिसहिताय चिन्तामणिधराय तथा चिन्तामणि नमः अव्यक्ताय परेशाय परेशाञ्च परायते ते मनोवाणीविहीनाय विघ्नेशाय नमो नमः नानामायाधरायैव मायिनां मोहकारिणे हीरं वाय नमस्तुभ्यं ब्रह्मणं पतये नमः दर्शय स्वनिजं रूपं भक्तेभ्याप्रीतिदायकं सनाथा हि वयन्ते न सर्वनाथाय ते नमः सुवतां तु पुराप्रादुराशिदेवो गजाननः तं दृष्ट्वा दण्वत् सर्वे प्रणता भक्तिभावता तानुत्थाप्य स्वयं दुण्डिर्वचन चेदमब्रवीत् स्तोत्रेण भावितो देवा प्रीतो नात्र संशयः